हा तत्र सरयु भवती वदति वा प्रथमश्लोकम्? वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। श्रीहर्ष पठामि संस्कृतम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। तत्पर्याप्तं। तत्र सुशीलक तत्र इष्टदेवता प्रार्थना। वसुदेवसुतं दैवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। तर्हि अत्र परिचयं कारयामि। प्रथमं तु अत्र अहम् उक्तवान् किल अत्र एतौ महोदयः भगिनी अत्र पालने प्रवर्तते। द्वादशी पालने इदानीमेव अस्माकं पालने समाप्तम्। अत्र भगिनी पालने कुर्वती अस्ति। तत्र वेङ्कटेश महोदयः बेङ्गलूरु जयनगरतः शास्त्रायमठ जनाः। तो मम भगिनी सुशीला इति सुशीला अनन्तरं तस्याः पुत्रद्वयं श्रीवत्सः श्रीहर्षः इति भिन्नेषु स्थानेषु। श्रीवत्सस्य पुत्री एषा सरयुः इति। इदानीं सरयुः प्रसिद्धः जातः। संयोजकः एषः। चैप्टर्स् इति वदामः किल संस्कृतभारती चैप्टर्स्। We got 40+ chapters in America. So अरुवैन् इति केन्द्रं सदर्न् कैलिफोर्निया मध्ये भवति। So महोदयः तत्र संयोजकः अस्ति। So मम भगिनी अग्रजा तस्याः पुत्रद्वयं श्रीवत्सः श्रीहर्षः इति। श्रीवत्सस्य पुत्री सरयुः इति तत्र। सरयु भवती कस्मिन् वर्गे पठति? ग्रेड् स्टाण्डर्ड्? ओहो भवतः पुत्रः पञ्चमवर्गे पठति। अर्जुनः अनिरुद्धः कनिष्ठः। अत्र वेङ्कटेश्वर महोदयस्य तु पुत्रद्वयमस्ति रामः श्यामः। तो तवोपि संस्कृतं सम्यक् वदतः। अत्र संस्कृतगृहं सर्वे संस्कृतं वदन्ति संस्कृतकार्यं कुर्वन्ति इत्यादिकम्। एषः श्यामः द्वितीयः 12th ग्रेड् पठति इदानीं कालेज् गच्छति। रामः प्रायः बिजि स्यात्। सः इदानीं द्वितीयं वर्षं समापयति किल सेकेण्ड् इयर् समापयति। सम्यक् उत्तमम्। तर्हि तत्र एवं कुर्मः एकं श्लोकं स्वीकृत्य वयं अग्रे कः श्लोकः एकक्षणम् अस्तु। अद्य एकं सुभाषितं पठामः। अस्तु वा? लिखन्ति वा? शीघ्रं लिखन्तु। एकं सुभाषितं पठित्वा गच्छामः वयम्। अस्ति लेखनी अस्ति पुस्तकमस्ति। काव्यशास्त्रविनोदेन लिखन्तु।
शास्त्र विनोदेन काव्यशास्त्र विनोदेन कालो गच्छति धीमताम् काव्यशास्त्र विनोदेन कालो गच्छति धीमताम् पुनः वदामि वा काव्यशास्त्र विनोदेन कालो गच्छति धीमताम् व्यसनेन तु मूर्खाणाम् व्यसनेन तु मूर्खाणां निद्रया कलहेन वा निद्रया कलहेन वा सो पुनः वदामि काव्यशास्त्र विनोदेन कालो गच्छति धीमतां व्यसनेन तु मूर्खाणां निद्रया कलहेन वा इति अहं जानामि भवती जानाति सम्यक् उत्तमं पूर्वम् एकवारं प्रायः पठितवन्तः वयं तत्र पदच्छेदः कथं एकैकं पदं वदामः अस्तु वा शीघ्रं सो तत्र सरयु प्रथमपादस्य पदानि कानि काव्यशास्त्र प्रथमपादः कः कौण्ट् करोतु अक्षराणि कौण्ट् करोतु पश्यतु का पश्यतु अत्र पश्यतु काव्यशास्त्र विनोदेन किल 8 अभवत् इत्युक्ते एकः पादः सो काव्यशास्त्र विनोदन इति प्रथमपादः तत्र कति पदानि सन्ति पदानि 2 कानि काव्यशास्त्र विनोदेन नास्ति एकमेव पदं किमर्थं समस्तपदं तत्र काव्यशास्त्र विनोद इति शब्दत्रयम् अस्ति परन्तु पदं तु एकमेव काव्यशास्त्र विनोदेन एकमेव पदम् अस्तु वा सो तत्र अहम् इदानीं दर्शयामि भवन्तः दृष्ट्वा मौल्याङ्कनं कुर्वन्तु अस्तु वा सो तत्र यदा वयं वर्गेषु पाठयामः विशेषतया ये बालाः देवनागरीं जानन्ति किल सो तेषां कृते हैण्डौट् न दद्मः झटिति श्लोकः कः भवति श्लोकं वयं वदामः ते श्लोकं श्रुत्वा श्लोकं लिखेयुः हस्तेन पुस्तके अभ्यासः भवति अनन्तरं वयं कुर्मः तेन उदाहरणम् अत्र द्रष्टुं शक्नुवन्ति वा भवन्तः सो प्रतिदोषं -0.1 तत्र 0 प्राप्नुवन्ति चेत् उत्तमं निर्दोषं लिखितवन्तः इति प्रतिदोषं -0.1 अंक मौल्याङ्कनं ते एव कुर्युः वयं तत्र दर्शयामः हैण्डौट् अपि दद्मः किल अनन्तरं सो तदनुगुणं कुर्मः सो तेन किं भवति श्रवणाभ्यासः तदनुगुणं लेखनाभ्यासः द्वयमपि भवति सम्यक् रीत्या मौल्याङ्कनम् अभवत् वा अस्तु काव्यशास्त्रविनोदेन इति प्रथमपादः द्वितीयपादः कालो गच्छति धीमताम् तत्र रम्या भवती वदति वा तत्र पदानि कानि कालो इति द्वितीयपदः परन्तु तत्र तु किमस्ति कालः सन्धिः तत्र कालः गच्छति तत्र तु विसर्गसन्धिः अस्ति कालः इति विसर्गः तत्र गा इति अनन्तरम् आगच्छति तदर्थमेव तत्र विसर्गस्य स्थाने अन्य किमपि भवति
अन्ततो गत्वा कालो इति भवति विसर्गसन्धिः कालः अनन्तरं गच्छति अनन्तरं धीमताम् धीमताम् उत्तमं तत्र सुशीलका भवती वदतु तृतीयपादः व्यसनेन मूर्खाणां वसनेन तु मूर्खाणां व्यसनेन तु मूर्खाणां पदानि कानि व्यसनेन अस्तु अनन्तरं पदं मूर्खाणां तु तु इति तु अस्ति मूर्खाणां अनन्तरं निद्राय कलहेन न मूर्खाणाम् इति पदं किल अनन्तरं पदेन अष्टे हा हा केवलं सः पादः अस्तु व्यसनेन तु मूर्खाणां मूर्खाणां तत्र खा इति महाप्राण अस्तु श्रीहर्ष निद्रया निद्रया अनन्तरं कलहेन वा कलहेन कलहेन अनन्तरं वा इति अनन्तरं पदम् अस्तु वा अनन्तरं सम्यक् इदानीम् एकैकं पदं स्वीकृत्य वयं तत्र पदस्य अर्थः कः इति चिन्तयामः 5 मिनिट्स् एव समापयामः तत्र काव्यशास्त्रविनोदेन इति अस्ति सो तत्र कीदृशं पदं काव्यशास्त्रविनोदः इति तत्र भवति यथा रामः रामेण विनोदः विनोदेन काव्यशास्त्रविनोदः इति पदं तत्र तृतीया विभक्तिः तत्र किं भवति अकारान्तः पुल्लिङ्गः काव्यशास्त्रविनोदशब्दः तृतीया विभक्तिः एकवचनम् इति भवति तत्र अर्थः कः काव्यम् इति जानन्ति किल भवन्तः काव्यं जानन्ति शास्त्रं जानन्ति विनोदः अपि जानन्ति विनोदः इत्युक्ते आनन्दं प्राप्नुमः इदानीमेव अत्र भोजनसमये अत्र वेङ्कटेश्वर महोदय अस्ति किल तस्य पुत्रः अधुना कालेज् मध्ये पठति रामः इति प्रथमः पुत्रः सः वीडियो गेमिङ्ग् अस्ति किल सः निष्णातः तस्मिन् विषये सः वीडियो गेम्स् क्रीडन् तस्मिन् विषये सः आसक्तिं प्राप्य वीडियो गेम्स् कथं रचनीयं तस्मिन् विषये सः पठति कालेज् मध्ये इदानीं ಸರಿಯೋ ಅರ್ಥ ಆಯ್ತಾ ನಾ ಹೇಳಿದ್ದ ಅವ್ರ ಮಗ ವಿಡಿಯೋ ಗೇಮ್ಸ್ ಆಡ್ತಾ ಬರೀ ಗೇಮ್ ಆಡೋದೇನು ಗೇಮ್ ಮಾಡೋದು ಹೇಗೆ ಅಂತ ಕಲ್ತ್ಕೊಳ್ಳೋಕೆ ಶುರು ಮಾಡ್ದ ಅವನು ಇವಾಗ ಅವನು ಅಲ್ಲಿ ಎಂಜಿನಿಯರಿಂಗ್ನಲ್ಲಿ ಅದೇ ಓದ್ತಿದ್ದಾನೆ ವಿಡಿಯೋ गेम्स् इत्युक्ते न केवलं तद् अन्य शास्त्राणि अपि सः पठति कंप्यूटर् सैन्स् मध्ये तस्य डिग्री भवति परन्तु कथं कश्चित् हव्यासः तन्नाम हाबि तदेव आसक्तिं प्राप्नुवन् अधुना तस्मिन् विषये एव ज्ञानं प्राप्तुम् इच्छति तद् आविष्करोति सः सम्यक् सो काव्यशास्त्रविनोदः काव्येन शास्त्रेण इत्युक्ते काव्यशास्त्रं यद् भवति तत्र समयं यापयन्तः विनोदं प्राप्नुवन्ति काव्यशास्त्र ಇದೆಲ್ಲ ಮಾಡ್ತಾ ಅದರೊಳಗೆ ಆನಂದ ಪಡ್ಕೋತಾರೆ काव्यशास्त्र विनोदेन तत्र गच्छति इति क्रियापदमस्ति गच्छति कः गच्छति कालः गच्छति कमपि न पृच्छति स्वयं गच्छति कालः तत्र कालः गच्छति केषां कालः गच्छति धीमतां कालः गच्छति धीमतः इत्युक्ते धीमान् इत्युक्ते कः सरयो धीः इत्युक्ते किं धीः इति एकं पदमस्ति अत्र नास्ति अन्यत्र अस्ति इति चिन्तयतु धीः इत्युक्ते किं बुद्धिः धीः बुद्धिः इति किञ्चित् वदामः परन्तु किञ्चित् धीः अपि बुद्धिः एव परन्तु तन्निमित्तमपि भिन्नः अर्थः भवति इदानीं तु बुद्धिः इति चिन्तयामः धीमान् इत्युक्ते किम् यस्य धीः अस्ति सः भवति धीमान् इति सो श्रीमान् इति
भवन्तः शृण्वन्ति श्रीमान् श्रीमान् इत्युक्ते श्रीः सम्पत् धनम् अस्ति सः श्रीमान् वयं जानीमः हनुमान् हनुमान् इत्युक्ते किं हनु अस्ति इति हनुमान् तत्र तथा तो श्रीमान् धीमान् हनुमान् तद् तथैव धी अन्तिमम् अक्षरं किम् अन्तिमम् अक्षरं किं तत् एकक्षणं म्यूट् करोतु अशिहर्ष भवतः ध्वनिः बहु आगच्छति सो धी इति अस्ति किल अन्तिमम् अक्षरं किम् धी इति अस्ति किल पदम् ईकारः ई इति अस्ति श्री तत्र अन्तिमम् अक्षरं किम् ई अस्ति हनुमान् तत्र हनु तो यत्र यत्र ई उ इत्यादिकं भवति तत्र मान् इति भवति श्रीमान् धीमान् हनुमान् परन्तु यत्र यत्र आ इति भवति गुण गुणवान् वान् भवति धन आ धनवान् भवति रूप रूपवान् इति भवति अस्तु वा सो आ भवति चेत् वान् तत्र सफिक्स् सेम् सफिक्स् आ भवति चेत् वान् व्यान् इव VAN वान् परन्तु आ इतर स्वरः भवति इत्युक्ते आ भवतु ई भवतु उ भवतु किमपि भवतु तदा मान् इति भवति अस्तु वा कश्चित् प्रत्ययः अनन्तरं वयं तस्मिन् प्रत्ययविषये अनन्तरं चर्चयामः अस्तु वा अस्तु धीमान् धीः अस्ति बुद्धिः अस्ति बुद्धिमान् तेषां धीमताम् इति भवति उदाहरणं मरुत् अस्ति मरुतां तत्र षष्ठी बहुवचने धीमतां कालः गच्छति धीमतां कालः कथं गच्छति धीमतां कालः काव्यशास्त्रविनोदेन गच्छति ते काव्यं पठन्ति शास्त्रम् इत्युक्ते उत्तम कार्येषु एव तेषां समयः गच्छति अन्यथा वाट्साप् यूट्यूब् इत्यादि दर्शनं सर्वदा फेस्बुक् इत्यादिकं तत्र समययापनं न कुर्वन्ति अथवा अन्यत् अस्ति किल अन्य दुर्विषयाः तत्र तेषां समयः न गच्छति इति यत्र काव्यशास्त्रविनोदेन धीमतां कालः गच्छति धीमतः सरयो धीमती अस्ति श्रीमान् श्रीमती बुद्धिमान् बुद्धिमती तथैव हनुमान् सपोज हनुमान् हैड ए सिस्टर तत्र किं भवति स्म हनुमती इति तस्याः नाम भवति स्म हनुमती अस्तु वा तथैव अत्र किं जातं धीमान् धीमतां सरयू तु धीमती अस्ति श्रीहर्ष अपि धीमान् अस्ति श्रीवत्सः अपि धीमान् श्रीहर्ष अपि धीमान् रम्या धीमती भवन्तः सर्वे धीमन्तः सन्ति तदर्थमेव भवन्तः आगच्छन्ति संस्कृतं पठन्ति अस्तु वा परन्तु अन्ये केचन सन्ति भवन्तः न अन्ये सन्ति केचन ते कीदृशाः मूर्खाः तेषां समयः कथं गच्छति व्यसनेन तु मूर्खाणां निद्रया कलहेन वा मूर्खाणामपि कालः गच्छति सर्वेषां कालः गच्छति मूर्खाणां कालः कथं गच्छति मूर्खाणां कालः व्यसनेन गच्छति व्यसनं नाम यत्किमपि यत् न करणीयं तद् पुनः पुनः यदा कुर्मः तदेव व्यसनं यत्किमपि भवतु फेस्बुक् आल् द टैम् अपि व्यसनं भवति इत्यादिकं यत्किमपि भवतु व्यसनम् इति येन यत् करणीयं कार्यं भवति तद् न कुर्मः अन्यत् किमपि कुर्मः तदेव व्यसनम् इति भवति मूर्खाणां कालः व्यसनेन गच्छति पुनः मूर्खाणां कालः कथं गच्छति निद्रया निद्रया गच्छति सामान्यतया वदन्ति 8 घण्टाः यावत् निद्रा करणीया इति वदन्ति यद्यपि तु
ये कार्यं कुर्वन्ति श्रीवत्सः श्रीहर्षः रम्या इत्यादयः भवन्तः तेषां समयः एव न भवति इंटर्नेशनल कॉल इत्यादिकं कृत्वा कृत्वा भवतां निद्रा गच्छति भवतु नाम परन्तु कदाचित् केचन जनाः एवमेव निद्रां कुर्वन्ति तत्र 8 घण्टा किं 10 घण्टाः अथवा यदा कदापि मनसि कश्चित् खेदः भवति निद्रां कुर्वन्ति निद्रया गच्छति पुनः कथं गच्छति कलहेन कलह इत्युक्ते विना कारणम् अन्यैः सह किमपि अभिप्रायभेदः एवं कलहः किमपि कुर्वन्ति तेन समयः गच्छति धीमतां कालः काव्यशास्त्रविनोदेन गच्छति मूर्खाणां कालः व्यसनेन गच्छति निद्रया गच्छति कलहेन गच्छति सरयो भवती कस्मिन् कैटेगरी मध्ये अस्ति प्रथमार्ध कैटेगरी मध्ये द्वितीयार्ध कैटेगरी मध्ये श्लोकः अस्ति श्लोके अर्धद्वयम् अस्ति किल प्रथमार्धः धीमतां कालः द्वितीयार्धः मूर्खाणां कालः भवती कुत्र आइडेंटिफाई करोति स्वयं स्वं कुत्र प्रथम कैटेगरी प्रथमार्धे उत्तमम् एकवारं श्लोकम् उक्त्वा समापयामः अस्तु वा रम्य भवती वदति वा श्लोकम् श्लोकं वदतु अनम्यूट श्रीवत्स तेन कालो गच्छति धीमतां व्यसनेन तु मूर्खाणां निद्रया कलहेन वा निद्रया कलहेन वा सम्यक् सुशीलक काव्यशास्त्रेण विनोदान काव्यशास्त्रविनोदेन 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 कालो गच्छति धीमतां व्यसनेन तु मूर्खाणां निद्रया कलहेन वा व्यसनेन तु मूर्खाणां निद्रया कलहेन वा तत्र किञ्चित् अल्पप्राण महाप्राण विषये अवधानं गच्छति धीमतां धी मूर्खाणां ख श्रीहर्ष काव्यशास्त्रविनोदेन कालो गच्छति धीमतां व्यसनेन तु मूर्खाणां निद्रायाः कलहेन वा निद्रायाः इत्युक्ते भिन्नं रूपं भवति निद्रया कलहेन वा नकारः न नागराज कलहेन वा सरयु भवती किंचित् सरागवत् वदति वा रागं योजयतु यथा श्लोकः काव्य एवं पश्यतु सरयु शृणोतु काव्यशास्त्रविनोदेन तथा किंचित् सरागवत् वदतु काव्यशास्त्रविनोदेन कालो गच्छति धीमतां व्यसनेन तु मूर्खाणां निद्राय कलहेन वा निद्रया वदतु निद्रया कलहेन वा पदं तु निद्रा इति भवति परन्तु अत्र रूपं निद्रया इति अस्तु वा तर्हि अत्र विरमामः मङ्गलश्लोकम् उक्त्वा पुनः अग्रिमसप्ताहे मिलामः अस्तु वा किमर्थमित्युक्ते तत्र मम प्रवासः अस्ति किल अत्र कार्यकर्तॄणां गृहाणि गन्तव्यानि मया अत्र सान्डियागो इति स्थानमस्ति यत्र वयं स्मः तत्र सान् फ्रान्सिस्को इत्यादि स्थानानि ततः प्रायः 400 मैल् दूरे भवति इत्युक्ते अबौट् 400 मैल्स् किमपि भवति सौत् तत्र आगतवान् सो सान्डियागोतः इतोपि दक्षिणदिशि गच्छामश्चेत्
मेक्सिको मेक्सिको आगच्छति border मेक्सिको मध्ये। तत्र देशः आगच्छति तत्र साण्डेगोतः अहम् उत्तरदिशि आगतवान् अर्वैन् इति उत्तरदिशि भवति एतद् नगरं लास् आञ्जलिस् इति नगरं जानन्ति किल ततः जस्ट् 1 hour इतः तत्र दूरे अस्ति अहम् इदानीम् इतः सिमि व्याली इतोपि एकं नगरम् इतोपि किञ्चित् उत्तरदिशि भवति तत्र गत्वा समाप्य श्वः प्रभाते पुनः नगरं गच्छामि अस्तु मङ्गलं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 एकं फोटो स्वीकुर्मः भवन्तः अपि आगच्छन्तु सामान्यतया वयम् एकं जूम् फोटो स्वीकुर्मः अत्र अत्र भगिनी आगच्छन्तु अस्तु तत्र स्वीकरोमि अस्तु वा सर्वे हसन्तु सम्यक् प्रायः आगतमिति चिन्तयामि किं जातम् अत्र किमपि जातम् आगतं वा इति आगतं स्यात् नागतं स क्षम्यतां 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 तत्र अहं प्रश्नः कृतवान् सम्यक् रीत्या तत्र एवं करणीयमासीत् जानामि इदानीं किं जातम् एतत्तु एतदस्ति किम् अस्ति एतद् लेप्टाप् अस्ति किल सो वेन् डेस्क्टाप् अस्ति इदानीम् आगतं स्यात् एकक्षणं चेक् करोमि अस्तु आगतम् उत्तमं सम्यक् धन्यवादः अस्तु शुभरात्रिः मिलामः राम राम अद्य विनोददिनः अद्य हास्यदिनः हास्यदिनमासीत् वा सम्यक् ओ तथा अस्ति वा तर्हि आगतम् अस्तु मिलामः